श्रीवाराही कवचस्य त्रिलोचन ऋषिः अनुष्टुप् छन्दः श्रीवाराही देवता ॐ बीजं ग्लौं शक्तिः स्वाहेति कीलकम्। मम सर्वशत्रुनाशनार्थे जपे विनियोगः। ध्यानम् ध्यात्वेन्द्रनीलवर्णाभां चन्द्रसूर्याग्निलोचनां विधिविष्णुहरेन्द्रादिमातृभैरवसेवितां ज्वलन्मणिगणप्रोक्तमकुटामाविलम्बिताम् अस्त्रशस्त्राणि सर्वाणि तत्तत्कार्योचितानि च एतैः समस्तैर्विविधं बिभ्रतीं मुसलं हलं पात्वा हिंस्रान् हि कवचं भुक्तिमुक्।